Okay.
Thank you.
तस्य नाशः अनेन ज्ञानेन भूत्।
ఉపయుక్త చైతన్య విషయకం అంగీకర్తవ్యం.
भवति सत्यभूतेन अधिष्ठानेनैव भवितव्यम् एवञ्च तत्र सत्यभूतं तावत् शुद्धचैतन्यम् उपहितचैतन्यं तावत् मिथ्या एवञ्च शुद्धचैतन्यस्यैव सत्यत्वात् तद्विषयकमेव अज्ञानं भवेत् एवञ्च उपहितचैतन्यविषयक अज्ञानेन जगत् उपपन्नं उत्पद्यते इति वक्तुं न शक्यते एव अज्ञानस्य शुद्धचैतन्यविषयकत्वमेव भवति भावतीमते यदन्यकृतम् उपहितचैतन्यस्य अज्ञानविषयत्वम् इति तत् असङ्गच्छते एवञ्च न्यायपूर्वोक्तरीत्या उपहितचैतन्य Thank you.
यदि शुद्ध ब्रह्म स्मरण ज्ञान स्यात्,
hitung sudah kan? Bayi sudah antar ya? Antar kan mas? Sudah marah. Berarti bayi kamu sudah marah. Ah sudah naik ya? Berarti bayi kamu? Berarti bayi kamu sudah naik ya ini pak? Berapa sih mona? Berapa?